देवानां मध्ये प्रवृत्तं युद्धम् अपि अस्मिन् रङ्गमञ्चे अस्माकं प्रतिभान्वितप्रियछात्राः नृत्यरूपेण प्रदर्शयन्ति। एतत् कथं भो? देवदानवाः तदानीं विद्यमानाः कां कथां स्वीकुर्वन्ति? महिषासुरमर्दिनी इति कथां प्रदर्शयन्तः स्मः। महिषासुरमर्दिनी इति वा? महिषासुरः कः? महिषासुरः एकः बलवान् असुरः आसीत्, शत्रुः आसीत्। तर्हि महिषासुरं के हन्ति? प्रथमा शैलपुत्री, द्वितीया ब्रह्मचारिणी, तृतीया चन्द्रघण्टा, चतुर्थी कूष्माण्डा, पंचमी स्कंदमाता, षष्ठी कात्यायनी, सप्तमी कालरात्रि, अष्टमी महागौरी, नवमी सिद्धिदात्री। एताः। अस्य नृत्यस्य महत्त्वं किम्? धर्मस्य विजयः अधर्मस्य नाशः इति सन्देशं ददाति। अतः अधुना सादरम् आमन्त्रयामि। तृतीया कक्षायाः छात्रान् ऐगिरी नन्दिनी इति गीतेन सह महिषासुरमर्दिनी इति नृत्यप्रस्तुतिं प्रदर्शयन्ति। कृपया करतलध्वनीनां तान् प्रोत्साहयन्तु। మహాశక్తిమంతులైన సరే, నిండి నేల ఏకమైనా సరే, నన్ను ఎవ్వరూ ఏమీ చెయ్యలేరు. నేనొక ప్రళయ భయంకరుడిని. నాకు మరణమా? ఒక ఆడదాని చేతిలో మరణమా? అమ్మా, మమ్మల్ని కాపాడు తల్లి. शैलपुत्री च, द्वितीयं ब्रह्मचारिणी, तृतीयं चन्द्रघण्टेति, कूष्माण्डेति चतुर्थकं, पंचमं स्कन्दमातेति, षष्ठं कात्यायनीति, सप्तमं कालरात्रीति, महागौरीति चाष्टमं, नवमं सिद्धिदात्रीति, नवदुर्गा प्रतिष्ठिता। ऐगिरि नन्दिनि नन्दितमोदिनि विश्वविनोदिनि नन्दिनुते, गिरिवर विन्ध्यशिरोधिनि वासिनि विष्णुविलासिनि जिष्णुनुते, भगवति हेशिति कण्ठकुटुम्बिनि भूरि कुटुम्बिनि भूरि कृते, जय जय हे महिषासुरमर्दिनि रम्यकपर्दिनि शैलसुते, भगवति हेशिति कण्ठकुटुम्बिनि भूरि कुटुम्बिनि भूरि कृते, जय जय हे महिषासुरमर्दिनि रम्यकपर्दिनि शैलसुते। నీ గుండెను నా త్రిశూలాయుధంకు చీల్చి శాశ్వతంగా నీకు మృత్యుగండి